प्रिय भक्तों, माता लक्ष्मी की कृपा से धन, समृद्धि और ऐश्वर्य प्राप्त होता है। शास्त्रों में कहा गया है कि माता लक्ष्मी की कृपा जिस घर पर होती है वहाँ धन, ऐश्वर्य और सुख समृद्धि का वास होता है। यदि आप भी चाहते हैं कि आपके जीवन में कभी धन की कमी ना हो तो आज हम आपको एक अद्भुत चमत्कारी मंत्र बताने जा रहे हैं। इसे सिर्फ 108 बार जाप करने से अचानक धन लाभ होता है, रुका हुआ पैसा वापस आता है, घर में सुख, शांति और बरकत बनी रहती है। माँ लक्ष्मी की कृपा से भाग्य चमक उठता है। अखंड धन संपत्ति पाने के लिए इस वीडियो को प्रेम पूर्वक लाइक कर दीजिए और चैनल को सब्सक्राइब कर दीजिए और कमेंट बॉक्स में जय माँ लक्ष्मी अवश्य लिख दीजिए। तो चलिए भक्तों, मंत्र का जाप करना प्रारंभ करते हैं। ओम ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ओम ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ओम ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ओम ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ओम ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ओम ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ओम ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ओम ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ओम ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ओम ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ओम ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ओम ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ओम ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ओम ह्रीं
महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः।
दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः।
दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा।
ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै
महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि
द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ
ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः।
दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा।
ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै
महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि
द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ
ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः।
दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा। ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा।
ॐ ह्रीं श्रीं महालक्ष्म्यै नमः। दन्तं मे देहि द्रव्यः स्वाहा।